सर्वेभ्यो नमस्कारः। मंगलश्लोकेन पाठस्य आरम्भं करोमि। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम वक्रतुंड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। ओम शांति शांति शांतिः। भवद्भ्यः सर्वेभ्यः अत्र 18 पाठः इत्यत्र स्वागतम्। एतावता अस्माभिः परिचयग्रन्थे प्रथमः पाठः, पुनश्च विभक्तिवल्लरी इत्यस्मिन् ग्रन्थे पञ्चमी विभक्तिपर्यन्तं पठनं कृतं। तदधुना अद्य आदौ विभक्तिवल्लरी इत्यस्मात् ग्रन्थात् कांश्चन अंशान् पुनः स्मृत्वा अग्रे षष्ठीविभक्तेः अभ्यासं कर्तुम् अग्रे गच्छामः। अतः आदौ द्वितीया विभक्तिः इत्यत्र आरभ्य पठितानां विषयाणां स्मरणं कुर्मः। तर्हि द्वितीया विभक्तिः कदा प्रयुज्यते इति अस्माभिः ज्ञातव्यम्। अत्र अहं स्तम्भद्वयं करोमि। एकत्र अहं लिखामि कारकम् इति पदं। कारकं नाम किम्? अधुना तावत् अर्थः इति चिन्तयन्तु। कारकम् इत्यस्य अर्थः इति चिन्तयन्तु। अत्र विशिष्टपदानि। कदा द्वितीया विभक्तेः प्रयोगः कर्तव्यः भवति? यदा कर्मपदं वाक्ये आवश्यकं भवति तदा द्वितीया विभक्तेः प्रयोगः कर्तव्यः। विशिष्टपदानि यदा भवन्ति तदापि वाक्ये द्वितीया विभक्तेः प्रयोगः कर्तव्यः। कानि तानि विशिष्टपदानि स्मरन्ति वा? वदन्तु मित्राणि। अभितः, परितः, उभयतः। अभितः, परितः, उभयतः, अधिवसति, अधितिष्ठति। सः इति द्वितीया विभक्तौ न अन्तर्भवति। सः इति द्वितीया विभक्तौ न अन्तर्भवति। अधिवसति, अधितिष्ठति। अधिवसति पुनश्च अधितिष्ठति। उपसर्गः नैव अधितिष्ठति। एतत् विना शब्दे। विना सम्यक्। विना स्वान्तं लबन्तं शत्रन्तं पद। तत्र कर्मपदम् इत्येव। कर्मपदमिति इत्थं द्वितीया विभक्तेः प्रयोगः। तदग्रे अधुना तृतीया विभक्तिः। केषु केषु अर्थेषु तृतीया विभक्तेः प्रयोगः क्रियते? विना शब्द। तत्तु विशिष्टपदानि। आदौ अत्र कस्मिन् अर्थे तृतीया विभक्तिः तद् वदन्तु आदौ। साधनं। साधनं। तदनन्तरं भावसूचकं। सम्यक्। भावसूचकं। सह, साकं, सार्धम्। अत्र समाप्तं वा? तदनन्तरम् अत्र विशिष्टपदानि लिखामि। भावसूचकम्। अहं द्विचक्रिकया मन्दिरं गच्छामि। द्विचक्रिकया मन्दिरं गच्छामि।
साधनं कुत्र साधनं? प्रयाणसाधनं। प्रयाणसाधनं प्रयाणसाधनं। साधनं अधिकखादनेन सः पीनः अस्ति। पीनः नाम फैट। अधिकखादनेन सः पीनः अस्ति। कारणं कारणं। कारणम् इत्यस्य पदान्तरं किम्? हेत्वर्थं हेतु हेतुः। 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 यदा हेतुः वक्तव्यः, यदा प्रयाणसाधनं वक्तव्यं, यदा भावसूचकम् इत्यस्य नामान्तरं किम्? सन्तोषेण दुःखेन तस्य तत्तु उदाहरणम् अस्ति। भावसूचकम् इत्यस्य उदाहरणं। किन्तु भावसूचकस्य इति पदस्य एव नामान्तरं किं? क्रियाविशेषणम्। क्रियाविशेषणम्। एतानि स्मर्तव्यानि। भवन्तः सर्वे गृहकार्यं कृतवन्तः। तत्र अवधानेन गृहकार्यम् अभ्यासकार्यं कर्तव्यं। तत्त्वमपि अवगन्तव्यं। केवलं वाक्यलेखनं मास्तु। तत्र किमर्थम् एषा विभक्तिः, कस्मिन् अर्थे एषा विभक्तिः इति अवधानपूर्वकम् अभ्यासकार्यं कुर्वन्तु। इदानीं विशिष्टानि पदानि यानि येषां प्रयोगे तृतीया विभक्तिः अपेक्ष्यते। अलम् अलम्। उत्तमम्। अङ्गविकारे तदत्र भवति। अङ्गविकारं सूचयितुं तृतीया विभक्तिः। नेत्रेण अन्धः इति अङ्गविकारः इति लिखामि अत्र। अङ्गविकारः। उत्तमम्। अत्र विशिष्टानि पदानि अलम्, सः, साकं, सार्धं। सः, साकं, सार्धं, त्रयाणामपि अर्थः समानः। अतः एकत्र एव अहं लिखामि। अपि अन्यानि पदानि? विना इत्यस्य शब्दस्य अपि तृतीयं विना। विना अपि अत्र पुनः अन्तर्भवति। अन्यानि पदानि सन्ति वा? स्मरन्ति चेत् अग्रे वदन्तु। इदानीं चतुर्थी विभक्तिविषये चर्चां कुर्मः। चतुर्थी विभक्तिः। कस्मिन् अर्थे चतुर्थी विभक्तेः प्रयोगः क्रियते? दानक्रिया तत्र दानक्रियायां किं पदं चतुर्थी विभक्तिम् आश्रयते? ಏನನ್ನು ಕೊಡುತ್ತೇವೆ ಅದು ಚತುರ್ಥಿ ವಿಭಕ್ತಿ ಮಹೋದಯ. पुनः वदतु। यस्मै वयं ವೈದ್ಯರ ರುಗ್ನಾಯ ಯಾರಿಗೆ ಕೊಡುತ್ತೇವೆ? यस्मै वस्तु दीयते, यस्मै वस्तु दीयते तत् चतुर्थी विभक्तिं प्राप्नोति। उत्तमम्। इदानीं तत्र नमः स्वस्ति तदत्र भवति। विशिष्टानि पदानि नमः, स्वस्ति, स्वाहा। महोदय भवतः दृश्यपटलं दृश्यपटलं न दृश्यते वा? अहं केवलं लिखन् अस्मि। अहं चिन्तयामि अहं दर्शयन् अस्मि इति। क्षम्यताम्। अधुना सर्वं दृश्यते वा?
आं महोदय। आम् महोदय। अहमत्र लिखामि, अहं चिन्तयामि भवन्तः पश्यन्ति इति। धन्यवादः सूचनार्थम्। अस्तु, नमः, स्वस्ति, स्वाहा। महोदय अलं शब्द तृतीया विभक्ति। अलम् अत्रापि आगच्छति। पठितं वा? अत्र अभ्यासग्रन्थे अलम् इत्यस्य उदाहरणम् आसीत् वा? तृतीया विभक्ति न महोदय। महोदय। तृतीया विभक्तौ अलमपि भवति, अत्रापि भवति अलं, किन्तु कस्मिन् अर्थे इति अग्रे पश्यामः। अन्यानि कानि पदानि अत्र? केचन धातवः सन्ति किल? द्रुह्यति, असूयति। द्रुह्, ಒಂದು ನಿಮಿಷ, ಅಕ್ಕಂಗೆ ಫೋನ್ ಮಾಡು, ನಾನು ಕ್ಲಾಸಲ್ಲಿ ಇದ್ದೀನಿ. ಅಸೂಯ, ಅಸೂಯತಿ, ತದನಂತರಂ रोचते रोचते, कल्पते कल्पते. ವೆರಿ ಗುಡ್, ಉತ್ತಮಂ. ಮಹೋದಯ ದ್ವಿತೀಯ ವಿಭಕ್ತಿಯಲ್ಲಿ ದ್ವಿಕರ್ಮಕ ಸೇರಿಸಲಿಲ್ಲ ಮಹೋದಯ. ತದತ್ರ लिखामि कर्मपदं द्विकर्मकः धातवः, द्विकर्मकाः इति लिखामि, द्विकर्मकाः। इतोपि सन्ति किल अत्र क्रियापदानि, चतुर्थी विभक्तिम् इच्छन्ति ते? ಕೋಪಗೊಳ್ಳುವುದು, ರುದ್ಯತಿ, रुध्यति, द्रुह् अत्र लिखितम्। ईर्ष्यति, ईर्ष्यति, कुप्यति, असूयति, दृह्यति, महोदय असूयति, लिखितम् अत्र, लिखितं किल अत्र असूयति इति? दृह्यति, तद्रुह् धातुः अत्र लिखितः अस्ति उपरि। तर्हि प्रायः चतुर्थी विभक्तिः समाप्ता। अधुना पञ्चमी विभक्तिः, पञ्चमी विभक्तिः। कस्मिन् अर्थे पञ्चमी विभक्तिः? भीतिः, भीतिः, भयಗೊಳ್ಳುವುದು, वियोगः, सपरेशन्, वियोगः, यत्र वियोगः भवति, सपरेशन्, यथा वृक्षात् पर्णं पतति तत्र वियोगः भवति, सपरेशन्, तत्र पञ्चमी विभक्तिः। अत्र भीतिः इति यस्मात् भयम् अनुभूयते तत् पदं पञ्चमी विभक्तिं स्वीकरोति। तत्र बिभ्यति इति अस्ति किल धातु, बिभ्यति। ऋते, विना, ऋते, उत्तमं, ऋते, अत्रापि विना। कारणं, हेतु। कारणं, अत्र हेतुः अथवा कारणं। लक्षणं, किम् उक्तवती भगिनी? रक्षणं, यस्मात् रक्षणं, यस्मात् रक्षणं। महोदय बहिः शब्दस्य उपयोगे बहिः, बहिः शब्दस्य प्रयोगे अपि पञ्चमी विभक्ति, बहिः, यस्मात् रक्षणं। पूर्वः परः, रामात् पूर्व पर शब्दयोः प्रयोगे अपि उत्तमम्। आरभ्यः, आरभ्यः, आरभ्य, डैश् आरभ्य। अस्तु,
अतः एते सर्वेपि अंशाः स्मर्तव्याः। यदा यदा भवन्तः वाक्यानि कथाः पद्यानि पठन्ति तत्र एकवारं पठन्तु, तदनन्तरं विचारं कुर्वन्तु। अत्र किमर्थम् एषा विभक्तिः अस्ति, तत्र विशिष्टपदम् अस्ति इत्यतः काचित् विभक्तिः लिखिता वा, अथवा अर्थः विशेषार्थः अस्ति इत्यतः काचित् विभक्तिः प्रयुक्ता वा इति तत्र स्वाध्यायः कर्तव्यः। तदा एव अयं विषयः भवतां मनस्सु सम्यक् समीचीनतया तिष्ठति। अधुना षष्ठीविभक्तेः पाठं पठामः। अयं प्रथमः ಮಹೋದಯ ಅಲಂ प्रसङ्गः। ಪದ್ಯ ಅಲಂ ಶಬ್ದ ಚತುರ್ಥಿ ವಿಭಕ್ತಿಗೆ ಹೇಗೆ ಬರುವುದು ಮಹೋದಯ? अन्ते वदामि, पाठस्य अन्ते वदामि। तर्हि अत्र षष्ठीविभक्तिः। यत्र सम्बन्धः दृश्यते, सम्बन्धः इति पदस्य अर्थः कनेक्शन, और रिलेशन। यत्र सम्बन्धः दृश्यते तत्र सम्बन्धवाचकस्य पदस्य षष्ठी भवति। सम्बन्धवाचकस्य पदस्य षष्ठी भवति। उदाहरणम्, एषा रामस्य लेखनी, एषा रामस्य लेखनी। तर्हि अत्र किम् अस्ति? लेखनी अस्ति, पुनश्च रामः अस्ति। लेखनी इति कश्चन पदार्थः, लेखनी इति कश्चन पदार्थः, रामः इति काचित् व्यक्तिः। इदानीं रामः लेखनी, अनयोः मध्ये कः सम्बन्धः वर्तते इत्युक्ते स्वामी रामः भवति लेखन्याः स्वामी। स्वामी इत्युक्ते ओनर्, मास्टर्। रामः लेखनी, लेखन्याः स्वामी कः? रामः। अतः इयं लेखनी, एषा लेखनी रामस्य भवति। एषा रामस्य लेखनी अस्ति। तर्हि अत्र कः सम्बन्धः अस्ति? वस्तु स्वामी सम्बन्धः, वस्तु स्वामी सम्बन्धः। एवमेव अग्रे पश्यामः। दिलीपः कश्चन गृहस्थः। अत्र चित्रे मध्ये यः अस्ति अस्य नाम दिलीपः, एषः गृहस्थः। तस्य बान्धवाः, बान्धवाः नाम बन्धुजनाः, तस्य बान्धवाः अधः निर्दिष्टाः सन्ति। निर्दिष्टाः नाम सूचिताः सन्ति। दिलीपस्य इतरेषां च सम्बन्धं वाक्यैः निर्दिशत। अस्माभिः वाक्यैः निर्देशः कर्तव्यः। एवं किञ्चित् दृश्येत। तर्हि दिलीपस्य डैश गोविंदः, दिलीपस्य अनुजः गोविंदः, डैश अनुजः गोविंदः, अथवा गोविंदः दिलीपः अनुजः इति एवम् अस्ति, क्षम्यतां। तर्हि गोविंदः कस्य अनुजः भवति? दिलीपः गोविन्दस्य अनुजः। तथा लिखितं वा अत्र? दिलीपः गोविन्दस्य अनुजः, दिलीपः गोविन्दस्य अनुजः। दिलीपः डैश पौत्रः, किम् उत्तरं भवति? रोहिण्याः पौत्रः। दिलीपः रोहिण्याः पौत्रः, नदी शब्दवत्।
दिलीपः डैश् पतिः दिलीपः कस्याः पतिः देवक्याः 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 पतिः दिलीपः आवुत्तः आवुत्तपदस्य कः अर्थः आवुत्त भगिनीपतिः भगिनीपतिः आवुत्तः सिस्टर्स् हस्बैंड अथवा ब्रदर इन लॉ इति उच्यते आवुत्तः सिस्टर्स भगिनीपतिः दिलीपः कस्य आवुत्तः श्रीकान्तस्य आवुत्तः श्रीकान्तस्य आवुत्तः दिलीपः कस्याः पितृव्यः सीतायाः पितृव्यः सीतायाः लता शब्दवत् रमा शब्दवत् दिलीपः सीतायाः पितृव्यः दिलीपः कस्याः पुत्रः नन्दिन्याः पुत्रः उत्तमं नन्दिन्याः पुत्रः दिलीपः कस्याः अग्रजः नलिन्याः नलिन्याः अग्रजः दिलीपः कस्याः देवरः रमायाः देवरः देवरः देवर शब्दस्य कः अर्थः भगिनीपतिः इति आवुत्तः देवरः देवरः इति पत्युः भ्राता गण्डन सहोदरः पत्युः भ्राता पत्युः कनिष्ठ भ्राता देवरः पत्युः कनिष्ठ भ्राता अनुजः अपि भवति पत्युः अनुजः इति देवरः जामाता जामाता इत्यस्य कः अर्थः जामाता नाम अत्ते अळिय पतिः पुत्र्याः पतिः जामाता जामाता इति पुल्लिङ्गपदम् तर्हि दिलीपः कस्याः जामाता उमायाः जामाता आकारान्त स्त्रीलिङ्गं पदम् उमायाः दिलीपः कस्य भागिनेयः श्रीधरस्य भागिनेयः भागिनेय शब्दस्य कः अर्थः भगिन्याः सुतः भगिन्याः सुतः सुतः भगिन्याः सुतः भागिनेयः अस्तु भगिन्याः सुतः भगिन्याः अपत्यं भागिनेयः उत्तमं तर्हि एते सर्वेपि दिलीपस्य बान्धवाः सन्ति एकैकस्यापि कश्चन सम्बन्धः वर्तते एतत् दृष्टम् इदानीम् अग्रे गच्छामः उचितैः षष्ट्यन्तरूपैः रिक्तस्थालानि पूरयत ये प्रथम अभ्यासस्य उत्तरम् उक्तवन्तः ते तूष्णीं भवन्तु अन्ये उत्तरं वदन्तु अहं नामोल्लेखं न करोमि भवन्तः एव उत्तराणि वदन्तु किन्तु ये प्रथमप्रश्नस्य उत्तराणि उक्तवन्तः ते पुनः मा वदन्तु तर्हि डैश् गृहाणि उन्नतानि भवन्ति अत्र बहुवचनस्य प्रयोगः वक्तव्यः धनिकानां गृहाणि उन्नतानि भवन्ति धनिकानां साधु डैश् जनाः रुचिः विभिन्ना भवति जनानां रुचिः विभिन्ना भवति जनान् अत्र सर्वत्र अहं तु म हलन्त् इत्येव लिखामि केवलम् अभ्यासार्थं किन्तु वस्तुतः अत्र जनानाम् अत्रापि धनिकानाम् इत्येव भवेत् अस्तु जनानां रुचिः विभिन्ना भवति अत्र कः सम्बन्धः अस्ति अयं षष्ठी विभक्तिः इति प्रश्नः नास्ति किन्तु रुचिः विभिन्ना अत्र
कश्चन सम्बन्धः अस्ति वा? रुचिः अभिरुचि अत्रापि स्त्रीलिङ्गम् अस्ति, अत्रापि स्त्रीलिङ्गम् अस्ति, किमर्थम्? कः सम्बन्धः अनयोः पदयोः मध्ये? विशेष्य विशेषण विशेष्य विशेषण भावः। अत्र विशेष्य पदं किम् अस्ति? रुचिः विशेष विशेषण पदं विभिन्न। अत्रापि अस्ति वा गृहाणि उन्नतानि? गृहाणि उन्नतानि विशेषण गृहाणि विशेष्य पदम् अस्तु। तृतीयं डैश कोलाहलेन अध्यापकः कुपितः। बालकानां कोलाहलेन अध्यापकाः कुपितः। उत्तमं। बालकानां। मम अपरः प्रश्नः, अत्र का विभक्तिः अस्ति? अत्र तृतीया विभक्ति। किमर्थं तृतीया विभक्तिः अस्ति? कारणः कारणं नपुंसकलिङ्गम् अथवा हेतुः। हेत्वर्थे तृतीया विभक्तिः। उत्तमम्। चतुर्थः प्रश्नः डैश व्यवहारं दृष्ट्वा वयं सन्तुष्टाः स्मः। भवतां व्यवहारं दृष्ट्वा वयं सन्तुष्टाः स्मः। पंचमं वाक्यं डैश कार्यालयः सुविशालः अस्ति। अन्ये उत्तरं वदन्तु। राधिका भगिनी, प्रतिभा भगिनी उत्तरं मा वदतु। डैश कार्यालयः सुविशालः अस्ति। अस्माकं कार्यालयः षष्ठी विभक्तेः अभ्यासः। अहम् इति प्रथमा विभक्तिः। अस्माकं कार्यालयः सुविशालः अस्ति। षष्ठं वाक्यं भवतः डैश गुच्छः कुत्र अस्ति? वदतु अवन्ती भगिनी। भवतः कुञ्चिकानां गुच्छः। गुच्छः इत्युक्ते बञ्च् इति अर्थः। कुञ्चिका नाम की इति अर्थः। भवतः कुञ्चिकानां गुच्छः कुत्र अस्ति? उत्तमम्। एषु दिनेषु डैश मूल्यम् अधिकम्। एषु दिनेषु वस्तूनां उत्तमम्। एषु दिनेषु वस्तूनां मूल्यम् अधिकम् अस्ति। तर्हि अत्र द्वितीयः अपि अभ्यासः समापितः। इदानीं तृतीयं पश्यामः। पठनं, श्रवणं, गमनम् इत्यादीनि पदानि। केवलम् एतानि त्रीणि पदानि इति न, इत्यादीनि पदानि, एतादृशानि पदानि भाववाचकानि इति उच्यन्ते। अत्र भाव इति शब्दस्य अपरः अर्थः। तृतीया विभक्तेः प्रसंगे भावः इत्यस्य अर्थः आसीत् इमोशन् इति, फीलिंग इमोशन् इति। अत्र षष्ठी विभक्तेः प्रसंगे भावः इति पदस्य अर्थः भवति क्रियावाचकत्वम्। क्रियावाचकत्वं। संस्कृते क्रिया इति पदस्य अपरं नाम अस्ति भावः इति। तर्हि पठनं नाम पठनक्रिया, श्रवणं नाम श्रवणक्रिया, गमनं नाम गमनक्रिया इत्यादीनि पदानि भाववाचकानि, क्रियावाचकानि पदानि सन्ति। किन्तु एतानि त्रीणि पदानि क्रियापदानि न सन्ति। पठति, शृणोति, गच्छति तानि क्रियापदानि। अत्र पठनं, श्रवणं, गमनं क्रियाम् एव बोधयति, किन्तु क्रियापदं नास्ति।
एतादृशानां भाववाचकपदानां, when we are using words like these which indicate an action but it is not a kriyapadam, एतादृशानां भाववाचक, भावं वाचयति, it expresses a kriya, तादृशानां पदानां योगे, योगे नाम प्रयोगे, कर्मपदस्य कर्तृपदस्य च षष्ठी विभक्तिः भवति। कर्मपदं सर्वदा कस्यां विभक्तौ भवति? द्वितीया विभक्तौ। द्वितीया विभक्तौ भवति। कर्तृपदं सर्वदा कस्यां विभक्तौ भवति? प्रथमा विभक्तौ। प्रथमा विभक्ति भवति। किन्तु अत्र अपवादः, एक्सेप्शन, अपवादः, अपवादः नाम एक्सेप्शन। What is this exception? यदा एतादृशानां भाववाचकपदानां प्रयोगः भवति तदा कर्मपदं कर्तृपदं च षष्ठी विभक्तिं स्वीकरोति। उदाहरणानि पश्यामः, तदा अयं विषयः भवतां सर्वेषां कृते स्पष्टः भविष्यति। तर्हि आवरणे दत्तानां शब्दानाम् उचितैः रूपैः रिक्तस्थलानि पूरयत। पश्यामः अत्र कानि रिक्तस्थलानि सन्ति। इदानीं वाक्यं किमस्ति? डैश आगमने विलम्बः नास्ति। कः आगच्छति? रामः आगच्छति, रामः आगच्छति। डैश आगमने इति अत्र कीदृशं पदमस्ति? आगमनम्। अत्र अस्य एव सप्तमी विभक्ति रूपम् अस्ति आगमने। अतः कर्तृपदं किम् अस्ति अस्मिन् वाक्ये? रामः। तस्य षष्ठी विभक्तिः अभवत्। रामस्य आगमने विलम्बः नास्ति, कर्तृपदस्य षष्ठी। एवं डैश अध्ययनेन ज्ञानं वर्धते। अत्र कर्मपदमस्ति पुस्तकम् इति, किन्तु पुस्तकस्य अध्ययनेन ज्ञानं वर्धते। अत्र अस्ति भाववाचकपदं, क्रियावाचकपदं, the word that indicates kriya but is not a kriya padam, it is a nama padam. अत्र किम् अस्ति? अध्ययनम्। पुस्तकस्य अध्ययनेन ज्ञानं वर्धते। रामस्य आगमने विलम्बः नास्ति। आगमने which forms? आगमने सप्तमी विभक्तिः। रामे आगमने फले श्रवणेन अहं सन्तुष्टः। गीतं, गीतस्य श्रवणेन अहं सन्तुष्टः। इदानीं मेघना भगिनी उत्तरं वदतु प्रथमस्य। एकः संशयः अस्ति महोदय। द्वितीय वाक्य अस्ति किल उदाहरणेन, तत् कर्मणि प्रयोगः वा? नैव नैव, वर्धते इति कर्तरिप्रयोगः एव। अस्तु, किन्तु तृतीय विभक्ति ज्ञानेन अस्ति, ज्ञानं अत्र कर्तृपदं किम् अस्ति? द्वितीयवाक्ये, अत्र अस्मिन् वाक्ये कर्तृपदं किम् अस्ति? किं वर्धते? ज्ञानं। ज्ञानम् एव कर्तृपदम् अस्ति। ज्ञानं प्रथमा विभक्तौ अस्ति। ज्ञानं वर्धते। पुस्तकस्य अध्ययनेन ज्ञानं वर्धते। कर्तृपदम् अत्र प्रथमा विभक्तौ अस्ति। ज्ञानं यथा वृक्षः वर्धते, मनुष्यः वर्धते, धनं वर्धते, ज्ञानं वर्धते। अस्तु, इदानीम् अत्र अभ्यासे प्रथमं वाक्यं विचिन्त्य वदतु। योग्यस्य
आहारस्य सेवनेन शक्तिः वर्धते। योग्यस्य आहारस्य इति अत्रापि षष्टि सेवनेन शक्तिः वर्धते। शक्तिः इति प्रथमा विभक्तिः। अनयोः पदयोः मध्ये कः सम्बन्धः अस्ति? रिलेशनशिप बिटवीन दीस् टू वर्ड्स? विशेष्य विशेषण भावः। अतः उभयत्रापि षष्ठी विभक्तिः। उत्तमं। द्वितीयस्य उत्तरम् अवन्ती भगिनी वदतु। ग्रन्थानाम् अध्ययनम् एवं सरस्वती इति अस्ति अत्र। नदी शब्दवत्। सरस्वत्या आराधनं। सरस्वत्याः आराधनं। पूर्णं वाक्यं वदतु। ग्रन्थानाम् अध्ययनम् एव सरस्वत्याः आराधनम्। सम्यक्। सरस्वत्याः आराधनं किं? ग्रन्थानाम् अध्ययनम् एव सरस्वत्याः आराधनम्। अहं पुष्पाणि समर्पयामि इति चेत् तत् न सरस्वत्याः आराधनं। ग्रन्थानाम् अध्ययनम् एव सरस्वत्याः आराधनम्। उत्तमम्। इदानीं सत्यप्रेमा भगिनी। प्रतिभा भगिनी। आं महोदय। उत्तरं तृतीयस्य। सः विषयस्य प्रतिपादनं सम्यक् कृतवान्। रूपालक्ष्मी भगिनी, अग्रिमं वाक्यम्। अद्य प्रातःकाले कार्यक्रमस्य उद्घाटनं जातम्। उत्तमं। राधिका भगिनी। भवान् शीघ्रं पुस्तकस्य अन्वेषणं करोतु। शरत् महोदय। भवान् शीघ्र पुस्तकेन। षष्ठं वाक्यं। सिक्स्थ सेंटेंस। वस्त्रादीनि दानेन पुण्यः लभ्यते। वक्तव्या। वस्त्रदीन्याः वस्त्रादीनाम् अत्र बहुवचने अस्ति। वस्त्रादीनि। आदिः आदीनि। अत्र वस्त्र अत्र लिखित्वा दर्शयामि। अत्र किम् अस्ति? वस्त्र प्लस् आदिः। वस्त्र प्लस् आदिः। वस्त्र आदीनि। अत्र विसर्गः नास्ति, क्षम्यताम्। आदिनी आदीनि विसर्गः नास्ति। तर्हि वस्त्रादिनी वस्त्रादीनि। अतः नपुंसकलिङ्गं बहुवचनं वस्त्रादीनाम् आदीनां। वस्त्रादीनां दानेन पुण्यं लभते। पूर्णं वाक्यं वदतु पुनरेकवारं। वस्त्रादीनां दानेन पुण्यं लभ्यते। अग्रिमं वाक्यमपि भवानेव वदतु। पण्डितः सदा ग्रन्थानां परिशीलनं करोति। ग्रन्थानाम्। उत्तमं। शरत् महोदय, अग्रिमं वाक्यं भवानेव वदतु। कर्मकरी पात्राणिनां प्रक्षालनं कृत्वा
गृहं गच्छति पात्रं फलशब्दवत् पात्रशब्दः पात्रं षष्ठी विभक्ति बहुवचनं पात्राणाम् पंडितः कर्मकरी पात्राणां प्रक्षालनं कृत्वा गृहं गच्छति अन्ये के सन्ति अद्य पाठे अन्य के सन्ति अद्य पाठे सर्वेषां नामानि अहम् उक्तवान् राधिका भगिनी कर्णः निर्धनाय कवचस्य कुण्डलस्य च दानं कृतवान् कवचस्य इति अङ्गीकरोमि यतोहि कवचं कुण्डलस्य कथं कुण्डलं नाम किम् न जानामि महोदय इयरिङ्ग् कति भवन्ति इयरिङ्ग् इयरिङ्ग् किविगे हाकोळोदु आभरण कुण्डलौ महोदय कुण्डलौ षष्ठी विभक्तिः कुण्डलयोः कवचस्य कुण्डलयोः तत्र द्वौ कर्णौ भवति किल द्वौ कर्णौ महोदय ಆಗ ಅಲ್ಲಿ ಕುಂಡಲ ಅಂತ ಬರಬೇಕಿತ್ತಲ್ಲ ಮಹೋದಯ ಇಲ್ಲ सत्यम् अत्र कुण्डले इति भवेत् अस्तु चिन्ता नास्ति कुण्डलयोः अन्तिमस्य वाक्यस्य उत्तरं मेघना भगिनी वदतु अहं मूल्याङ्कानां नाणकानां संग्रहं करोमि नाणकं फलं पात्रं नाणकानां मूल्याङ्कानां संग्रहं कलेक्शन करोमि उत्तमम् अग्रे गच्छामः इदानीम् अत्र किम् अस्ति दूरवाणी आगता कोलाहलः श्रुतः पानीयं पीतवान् पुस्तकं पठितवान् गणनां परिशीलितवान् जनकः आहूतवान् द्वारं पिहितवान् विद्युत् गता यानम् आरूढवान् देवं नमस्कृतवान् वस्तूनि क्रीतवान् अत्र किं कार्यं कर्तव्यम् उमेशस्य दिनचर्यायाः कानिचन कार्याणि पूर्वं चित्ररूपेण निर्दिष्टानि एतत् चित्रं दृष्ट्वा कस्य अनन्तरं किं कृतं किं जातम् इति वाक्यैः लिखत देवस्य नमस्कारस्य अनन्तरं यदा वयम् अनन्तरम् इति शब्दं प्रयुञ्ज्महे तदा षष्ठी विभक्तिः देवस्य नमस्कारस्य अनन्तरं विद्युत् गता तर्हि अत्र दिनचर्या इत्युक्ते दिनचर्या डेली रूटीन् दिनचर्या तर्हि आदौ किं कार्यं भवति देवस्य नमस्कारस्य अनन्तरं विद्युत् गता तर्हि एतत् 1 2 3 4 5 6 एवं लिखामः 7 8 9 10 11 इदानीं देवस्य नमस्कारस्य अनन्तरं विद्युत् गता द्वितीयं वाक्यं वदतु प्रतिभा भगिनी महोदय विद्युतः गतेन गमनस्य अनन्तरं जनकः आहूतवान्
विद्युतः गमनस्य विद्युत् इति शब्दस्य षष्ठी विभक्ति रूपमस्ति विद्युतः गता तत्र किं गमनं विद्युतः गमनस्य अनन्तरं जनकः आहूतवान् उत्तमं मेघना भगिनी मेघना भगिनी ओ सॉरी जनकस्य आह्वानस्य अनन्तरम् उमेशः पठितवान् किं पठितवान् पुस्तकं पठितवान् उत्तमं जनकस्य आह्वानस्य अनन्तरम् उमेशः पुस्तकं पठितवान् साधु राधिका भगिनी पुस्तकस्य पठनस्य महोदय पठनं पुस्तकस्य पठनस्य अनन्तरं कोलाहलः श्रुतः उत्तमं पुस्तकस्य पठनस्य अनन्तरं कोलाहलः श्रुतः अग्रे कः वदति यः उत्तरं जानाति सः वदतु यः उत्तरं सम्यक् न जानाति अपि प्रयत्नं करोतु अत्र श्रुतः इत्यत्र किं भवति श्रवणेन इदानीं वाक्यं किं भवति कोलाहलस्य श्रवणेन अनन्तरं दूरवाणी श्रवणेन अनन्तरं वा श्रवणस्य अनन्तरं कोलाहलस्य श्रवणस्य अनन्तरं दूरवाणी आगता उत्तमं कोलाहलस्य श्रवणस्य अनन्तरं दूरवाणी आगता अग्रिमं वाक्यं कः वदति अत्र आगता इत्यत्र आगमनम् दूरवाण्याः आगमनस्य अनन्तरम् उमेशः पानीयं पीतवान् साधु अग्रे अग्रिमं वाक्यं पीतवान् अत्र पानं पानीयस्य पानस्य पीतस्य पानं पानस्य पानीयस्य पानस्य अनन्तरम् उमेशः गणनां परिशीलितवान् उत्तमम् अग्रिमं वाक्यं किं भवति अन्यः कोऽपि वदतु राधिका भगिनी पुनः मा वदतु गणनस्य अत्र किं गणनाम् इति अस्ति गणनाम् इति अस्ति ओ सारी गणना सीता लता रूपालक्ष्मी भगिनी गणानां गणनायाः सारी एकनिमिषं रूपालक्ष्मी भगिनी उत्तरं वदेत् तदनन्तरम् अहं भवत्याः प्रश्नस्य उत्तरं वदामि रूपालक्ष्मी भगिनी गणनायाः सर वदतु गणनाय परिशीलनं
अनन्तरं भरत सर अनन्तरं भवति चेत् षष्ठी विभक्तिः तर्हि कथं परिशीलनं परिशीलनस्य परिशीलनस्य अनन्तरम् ओके परिशीलनस्य अनन्तरम् उमेशः द्वारं पिहितवान् उत्तमं द्वारं पिहितवान् राधिका भगिनी भवत्याः कः प्रश्नः आसीत् गणनाम् अर्थ ಎಂತ ಅಂತೇಳಿ ಮಹೋದಯ ಆ? ಗಣನಾಮ್ ಅಂತೇಳಿ ಬಂತಲ್ಲ ಅದರ ಅರ್ಥ ಗಣನ ನಾಮ ಕೌಂಟಿಂಗ್ ಕೌಂಟಿಂಗ್ ಗಣಯತಿ ಧನಂ ಗಣಯತಿ ಅಂಕಾನ್ ಗಣಯತಿ ಭವನಾನಿ ಗಣಯತಿ ಅಥ ಗಣನಾ अत्र अम् इति रूपं न भवति आ इत्येव रूपं भवति पिहितवान् इति पिधानं वा उद्घाटनं वा पिधानम् अस्तु ಮಹೋದಯ ಆಗಲ್ಲಿ ಗಣನಾಮ್ ಯಾಕೆ ಬಂತು ಮಹೋದಯ ಗಣನಾ ಗಣನೆಯ ಪರಿಶೀಲನೆ ಮಾಡಿದನು भवत्याः प्रश्नः कः इति अहम् अवगच्छामि सर्वत्र पठनं श्रवणम् इति अस्ति अत्र किमर्थं गणना इति अस्ति अत्र स्त्रीलिङ्गम् अस्ति अत्र नपुंसकलिङ्गम् अस्ति पठनं श्रवणं कीर्तनं किन्तु अत्र स्त्रीलिङ्गम् अस्ति किमर्थम् एवम् इति उत्तमः प्रश्नः स्त्रीलिङ्गम् अस्ति अस्य उत्तरं वक्तुम् अहं धातुपाठं दर्शयामि अत्र गणयति इति लिखितवान् एषः धातुः कुत्र अस्ति इत्युक्ते अस्य गणस्य नाम अस्ति चुरादिः चुरादिः इति धातुपाठे एकः गणः अस्ति गणस्य नाम नेम् आफ् अ ग्रूप् आफ् धातुस् So for whichever dhatu which is part of this churadi gana, we can have two forms. One is gananam is also acceptable. Gananam is also acceptable. The alternate is ganana. This double form 1 and 2, this double form is only for those dhatus that are there in the churadi gana, which is in the 10th group. Churadi gana is the 10th group in the dhatu pata. Gananam also we can say, ganana also we can say. Because in the particular example in the Vibhakti Vallari book, it was given gananam. So they had used which lingam here? They had used three lingam here, gananam, latam. Therefore, I told we should use gananayaha only. ಅದು ನಿಜಂತವ ಮಹೋದಯ Nijanta, now you don't confuse. Churadi gana, all dhatus will be nijanta only in Churadi gana. Yeah. Agrimam vakyam Meghana Bhagini vadatu. पिहितवान् पिधानमेव किल Pidhanam. द्वारस्य पिधानस्य अनन्तरम् उमेशः यानम् आरूढवान् उत्तमं यानम् आरूढवान् अग्रिमं वाक्यं यः कोऽपि वदतु आरूढवान् इत्यस्य किं भवति आरोहणम् उत्तमम् आरोहणम् यानस्य आरोहणस्य अनन्तरम् उमेशः वस्तूनि क्रीतवान् उत्तमं क्रीतवान् इति पदस्य रूपं किं भवति क्रियते क्रयणम् ओके क्रयणं रूपम् ओके वाक्यं किं भवति
वस्तूनां क्रयणस्य अनन्तरम् उमेशः किमपि न करोति। वस्तूनां क्रयणस्य अनन्तरम् उमेशः किमपि न करोति इति अत्र वाक्यस्य उदाहरणम्। अस्तु, इदानीम् अग्रे गच्छामः। एतानि वाक्यानि अस्माभिः अवलोकितानि। इदानीं सुनीलः इति अपरः अस्ति। यानि कार्याणि कृतवान् तेषाम् आवली अधः अस्ति। तदाधारेण सः कस्मात् पूर्वं किं कृतवान् इति निर्दिशत। अत्र पूर्वम् इति अस्ति। पूर्वम् इति पदम् अस्ति चेत् का विभक्तिः? षष्ठी पंचमी पूर्वपरम्। नो पूर्वपरम् पंचमी विभक्तिः। अतः अत्र किम् अस्ति? अत्र अन्तिमं कार्यं यत् सुनीलेन कृतम् अस्ति, देवान् स्मृतवान् इति। अतः देवानां स्मरणतः पूर्वं सुनीलः श्लोकान् कण्ठस्थीकृतवान्। रिवर्स् आर्डर् अस्ति। अन्तिमं कार्यम् अस्ति देवान् स्मृतवान्। तत्पूर्वं सुनीलः किं कृतवान्? श्लोकान् कण्ठस्थीकृतवान्। तत्पूर्वं किं कृतवान्? फलानि खादितवान्। तत्पूर्वं बालान् पाठितवान्। तत्पूर्वं पत्रिकाः पठितवान्। एवं तर्हि प्रथमं वाक्यमस्ति देवानां स्मरणतः। तः इति भवन्तः जानन्ति किल? तः इति योजनेन पंचमी विभक्तिः, सरलमार्गः। द्वितीयं वाक्यं किं भवति? क्षम्यतां महोदय, स्मरणात् इति भवति वा? स्मरणात् पूर्वं स्मरणात् अथवा स्मरणतः पंचमी विभक्तिं साधयितुं सरलः एकः मार्गः अस्ति। केवलं तः इति योजनम्। ग्रामात् अथवा ग्रामतः, नगरात् अथवा नगरतः। अत्र तः इति लिखितं, किन्तु अस्य विकल्परूपम् आल्टर्नेट् रूपं भवति स्मरणात्। रूपद्वयमपि समानं। पंचमी विभक्ति पाठे अयं विषयः पठितः अस्माभिः सर्वैः। कः वक्तुं शक्नोति अग्रिमं वाक्यं? लोकानां कण्ठस्थीकरणतः पूर्वं सुनीलः फलानि खादितवान्। श्लोकानां कण्ठस्थीकरणतः पूर्वं सुनीलः फलानि खादितवान्। मेघना, अग्रिमं वाक्यं? फलानां खादिततः पूर्वं। खादितवान् इत्यत्र खादनम्। अस्तु, फलानां खादनात् पूर्वं सुनीलः बालान् पाठितवान्। उत्तमम्, उत्तमम्। अवन्ती भगिनी, अग्रिमं वाक्यं? अत्र बहुवचने अस्ति। बालान् इति बहुवचने। बालानां पाठनतः पूर्वं सुनीलः पत्रिकाः पठितवान्। उत्तमम्, उत्तमं, साधु उत्तरम्। इदानीं रूपालक्ष्मी भगिनी, लिखितवान् इत्यस्य लेखनं वाक्यं वदति वा? क्षम्यताम्, अत्र पठितवान् अस्ति किल, तर्हि अत्र पठनम् इति वक्तव्यम्। इतः वाक्यं पत्रिकायाः पठनं पठनात्
पठनात् उत्तमं। पूर्वं हम्म। सुनीलः पत्राणि लिखितवान्। आदौ किन्तु अत्र बहुवचने अस्ति पत्रिकाः इति। तर्हि वाक्यं किं भवति? पत्रिकानाम् अल पत्रिकाणां पठनात् पूर्वं पत्राणि लिखितवान्। उत्तमं। शरत् पत्रिकाणां महोदयः नत्वा बरुत्ता सरले पतरिकाणां पत्रिकाणां पत्रिकाणां पूर्वपद का ಇದೆಯಲ್ಲ सरले ಅದಕ್ಕೆ चिन्ता नास्ति। का अस्ति चेदपि अत्र नत्वं भवति। नत्वं भवति। अग्रिमं वाक्यं कोऽपि वदति वा? अत्र लिखितवान् इत्यस्य लेखनम् इति भवति। पत्राणां लेखनतः पूर्वं सुनीलः वस्त्राणि क्षालितवान्। उत्तमं। क्षालितवान् इत्यस्य किं भवति? क्षालनम्। अग्रिमं वाक्यं यः कोऽपि वदतु, यः जानाति सः वदतु। वस्त्राणां क्षालनात् पूर्वं सुनीलः सस्यानि आरोपितवान्। उत्तमम्। आरोपितवान्। अत्र किं भवति? आरोपणम्। आरोपणम्। सस्यानाम् आरोपणतः पूर्वं सुनीलः मित्राणि दृष्टवान्। साधु। दृष्टवान् इत्यस्य किं भवति? दर्शनम्। दर्शनम्। वाक्यं कः वदति? का वदति? मित्राणां दर्शनात् पूर्वं सुनीलः वस्तूनि क्रीतवान्। मित्राणां दर्शनतः अथवा दर्शनात् पूर्वं वस्तूनि क्रीतवान्। अन्तिमं वाक्यं क्रीतवान् इत्यस्य किं रूपं? क्रयणं। क्रयणम्। अवन्ती भगिनी, उत्तरं किम् अत्र? यः जानाति वदन्तु। वस्तूनां क्रयणतः पूर्वं सुनीलः आपणं गतवान्। उत्तमं। तर्हि अयम् अभ्यासः अपि समापितः। इदानीम् अत्र किम् अस्ति? अध्यापकः कस्याः केषां कासां प्रतिभां दृष्टवान्। प्रतिभा इत्युक्ते टैलेंट, क्रिएटिविटी इति अर्थः संस्कृतभाषायां। दृष्टवान् न दृष्टवान् इति अधः निर्दिष्टमस्ति। तदाधारेण वाक्यानि रचयत। कथं लिखितम् अस्ति अत्र? अध्यापकः एवं वा? वाक्यम् एवं भवति। अध्यापकः, अत्र सः इति आसीत्। अध्यापकः तस्य प्रतिभां दृष्टवान्, एतस्य प्रतिभां न दृष्टवान्। एतस्य इत्यत्र एषः इति आसीत्। अध्यापकः प्रतिभां दृष्टवान्, अध्यापकः प्रतिभां न दृष्टवान्। तर्हि अत्र अध्यापकः तस्य प्रतिभां दृष्टवान्, एतस्य प्रतिभां न दृष्टवान्। द्वितीयं वाक्यं किं भवति? अध्यापकः एतस्याः पूर्णं। राधिका भगिनी पूर्णं वाक्यं वदतु। अध्यापकः
तस्याः प्रतिभां दृष्टवान् एतस्याः प्रतिभां न दृष्टवान् प्रतिभा भगिनी अग्रिमं वाक्यम् अध्यापकः भवतः प्रतिभां दृष्टवान् भवत्याः प्रतिभां न दृष्टवान् रूपालक्ष्मी भगिनी अध्यापकः एताः न तो या शब्दा या लिंगा या विभक्ति एताः एताः विभक्ति एतद् शब्दः एतत् शब्दः क्षम्यताम् एतद् शब्दः स्त्रीलिङ्गः स्त्रीलिङ्गं लिङ्गं प्रथमा विभक्तिः प्रथमा विभक्तिः बहुवचनं बहुवचनं इवाग ನೀವ್ ಹೇಳ್ಬೇಕಾಗಿರೋದು ಏತತ್ ಶಬ್ದಃ ಸ್ತ್ರೀಲಿಂಗಂ ಷಷ್ಠಿ ವಿಭಕ್ತಿಃ ಬಹುವಚನಂ ಶಬ್ದಗಳನ್ನ ಗಟ್ಟಿ ಮಾಡ್ಕೋಬೇಕು ಪ್ರನೌನ್ ಬಂದ ಹ್ಮ್ ಪ್ರನೌನ್ಸ್ ಬಂದ ಎಲ್ಲಾ ಸರ್ವನಾಮ ಶಬ್ದಗಳನ್ನು ಗಟ್ಟಿ ಮಾಡ್ಕೋಬೇಕು ಅದಕ್ಕೆ एतासां ಅಭ್ಯಾಸ महोदय ಕೊಡತ್ತು किं भवति रूपम् एतासां एतासां वाक्यं वाक्यं वाक्यम् अध्यापकः एतासां प्रतिभां दृष्टवान् एतेषां प्रतिभां न दृष्टवान् साधु ರೂಪಾಲಕ್ಷ್ಮಿ ಭಗಿನಿ ಶಬ್ದಗಳನ್ನ ಗಟ್ಟಿ ಮಾಡ್ಕೋಬೇಕು ಓಕೆ ಓಕೆ ಸರ್ अग्रिमं कः वदति ते ताः मेघना भगिनी मेघना मेघना वदतु अध्यापकः तेषां प्रतिभां दृष्टवान् तासां प्रतिभां न दृष्टवान् शरत् महोदयः अहं वयं अध्यापकः अस्माकं प्रतिभां दृष्टवान् अस्माकम् अत्र भवति अहम् एकवचने अस्ति षष्ठी विभक्तिः एकवचनम् अस्मत् शब्दः मां मम सारी मम अध्यापकः मम प्रतिभां दृष्टवान् अस्माकं प्रतिभां न दृष्टवान् उत्तमं साधु उत्तरम् अन्तिमम् अवन्ती भगिनी भवत्यः भवन्तः अध्यापकः भवतां भवत्यां सारी भवती न भवत्याः इज स्त्रीलिंग भवतीनां भवतीनां प्रतिभां दृष्टवान् and भवतां maybe I'm not भवतां okay भवतां प्रतिभां न दृष्टवान् साधु अग्रे गच्छामः अत्र किम् अस्ति केवलम् अस्माकं स्मरणार्थं रूपाणि अत्र सर्वाणि षष्ठी विभक्त्यन्तानि रूपाणि लिखितानि सन्ति पुल्लिङ्गे इकारान्तम् एकवचने हरेः बहुवचने हरीणाम् गुरोः गुरूणां पितुः पितॄणां कर्तुः कर्तॄणाम् इति पुल्लिङ्गे स्त्रीलिङ्गे इकारान्तः मतेः मतीनां मत्याः मतीनां मत्याः मतेः अपि भवति किल तत्र रूपद्वयं शक्यते शब्दपाठः
मत्याः अपि अस्ति मतेः अपि अस्ति इति अहं चिन्तयामि। रूपद्वयमपि भवति, मतेः मत्याः, मतेः मत्याः। अतः अत्र एकं रूपं दत्तम् अस्ति, यथा हरेः तथैव मतेः। छात्राणां भ्रमः मा भवतु इति सदृशं रूपं, सिमिलर् रूपम् अत्र लिखितम् अस्ति। मतेः मतीनां, धेनोः धेनूनां, मातुः मातॄणां, यथा पुल्लिङ्गे तथैव स्त्रीलिङ्गे अपि। नपुंसकलिङ्गे ह्रस्व इकारान्तं पदं दधि शब्दः, दध्नः दध्नाम्, किन्तु उकारान्त शब्दस्य सूक्ष्मः भेदः, मधुनः मधूनाम् इति अस्ति। एवम् अत्र शब्दानां षष्ठी विभक्ति रूपाणि लिखितानि सन्ति। इदानीम् एतानि रूपाणि लेखनीयानि। धृतिः एकवचने किं भवति? षष्ठी एकवचने धृतेः ऋतेः, बहुवचने धृतीनाम् धृतीनां। सर्वत्र अत्र दीर्घस्वरः भवति। तरुः, गुरुः, तरोः तरोः, बहुवचने तरूणाम् तरूणाम्। उत्तमम्। दाता, अत्र स्मरन्तु दातृशब्दः, धातुः यथा धातॄणाम् पितृशब्दः। एकवचने धातुः धातॄणाम् दातॄणां like पितुः। धातु उत्तमम्। दुहिता स्त्रीलिङ्गशब्दः, अत्र मूलं प्रातिपदिकं किम्? दुहितृ, मातृशब्द। sorry दुहितुः दुहितॄणाम् दुहितॄणाम्, दुहितॄणाम्। मेघना भगिनी वदतु। रज्जुः, उकारान्त स्त्रीलिङ्गशब्दः, किन्तु रूपं समानम्। रज्जोः रज्जूनाम्। उत्तमं। साधु। यथा गुरो गुरूणां तथैव रज्जोः रज्जूनाम्। अवन्ती भगिनी। अवधिः, हरिः, हरिः। अवधेः and अवधीनां। वेरी गुड। अवधेः अवधीनाम्। But it will be naam, Very no, good. not na. No or no. नकारः, नकारः। रूपालक्ष्मी भगिनी। शाटु, शलाटोः वेरी गुड। शलाटोः शलाटूनां शलाटूनाम्। कः अर्थः पदस्य इति अग्रे पश्यामः। शलाटुः पश्यामः अत्र कोशे। शलाटुः अहमपि न जानामि। शलाटु। अपक्वफलं, रॉ अपक्वफलं, रॉ फ्रूट इज कॉल्ड शलाटुः। माविनकायि आम्रशलाटुः, आम्रशलाटुं विशेषणं पदमस्ति। आम्रम्, आम्रशलाटुं। प्रशस्तिः किं रूपं भवति? कोऽपि वदतु। हरिः स्त्री मतिः मतिः, मतिः याः प्रशस्तीनाम् प्रशस्तेः, प्रशस्तेः प्रशस्तेः, प्रशस्तीनां, मतीनां। साधु। निघण्टुः, निघण्टोः गुड। निघण्टूनां निघण्टूनां। भ्राता, भ्रातुः भ्रातॄणाम्
शत्रूणां साधु इदानीम् अत्र किम् अस्ति डैश पिता आगतः वाक्यं किं भवति रघोः पिता आगतः रघोः पिता आगतः डैश वक्ता सम्माननं कृतं वक्तुः महोदय वक्तुः सम्माननं कृतं अग्रे यातुः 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 याता यातृशब्दः यातुः सहोदरः पलायितः डैश माधुर्यम् अवर्णनीयं मधुनः नपुंसकलिङ्गम् नपुंसकलिङ्गं पदं मधुनः डैश प्रकृतिः आराधकाः भवेम प्रकृतेः किं प्रकृत्याः प्रकृतेः इदानीं प्रकृतेः राधिका भगिनी प्रतिभा भगिनी उत्तराणि मा वदन्तु मा वदतु वदतां मा वदतां राधिका भगिनी प्रतिभा भगिनी उत्तराणि मा वदताम् अन्ये वदन्तु डैश परिचयः कृतः कवेः डैश दैर्घ्यं भवान् जानातु रज्जोः वेरी गुड रज्जोः डैश उल्लङ्घनं खेदाय भवेत् रूढे अस्य वाक्यस्य अर्थः कः रूढेः उल्लङ्घनं खेदाय भवेत् उल्लङ्घनं खेदाय भवेत् साधु अस्य वाक्यस्य कः अर्थः ಬ್ರೇಕಿಂಗ್ ರೂಢಿಯಲ್ಲಿ ಇರೋದನ್ನ ಉಲ್ಲಂಘನೆ ಮಾಡಿದ್ರೆ ಅದು ಬೇಜಾರಾಗುತ್ತೆ ಅಂತ ಓಕೆ ಉತ್ತಮ ಡ್ಯಾಶ್ ನಾಶಃ ಕರಣೀಯಃ ಜಂತೋಃ नाशः करोति ನಾಶಃ अत्र नकारं योजयेत् अन्तिमं वाक्यं अभिरुचेः अभिरुचेः अवगमनम् आवश्यकम् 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 अत्र सर्वाणि पदानि ज्ञातानि वा अज्ञातं पदं किमपि अस्ति वा धृतिः तरुः नाम वृक्षः तरुः इस् ट्री दाता गिवर् दुहिता डाटर रज्जुः ಅಂದ್ರೆ ರೋಪ್ ಅವಧಿಹಿ ಅಂದ್ರೆ ಲಿಮಿಟ್ ದುಹಿತ ಡಾಟರ್ ಇನ್ ಲಾ ಅಲ್ವಾ ಇಲ್ಲ ಇಲ್ಲ ಡಾಟರ್ ಶಲಾಟುಃ ನೋಡಿದ್ವಿ ಅಪಕ್ವ ಫಲಂ ಪ್ರಶಸ್ತಿ ಅಂದ್ರೆ ಇದು ಪ್ರಶಸ್ತಿನ ಅಂತ ಹೇಳ್ತಾರೆ ಕನ್ನಡದಲ್ಲಿ ನಿಘಂಟುಃ ಅಂದ್ರೆ ಪಾರಿತೋಷಕ ತದೇವ ಪ್ರಶಸ್ತಿ ನಿಘಂಟುಃ ಅಂದ್ರೆ ಡಿಕ್ಷನರಿ ಕೋಶ ಪದಕೋಶಃ ಭ್ರಾತಾ ಬ್ರದರ್ ಇಲ್ಲಿ ಸಹೋದರಃ ಪಲಾಯಿತಃ ಸಮ್ಮಾನನಂ ಪಿತಾ ಆಗತಃ ಗೊತ್ತಿರೋ ಪದಗಳು ಇಲ್ಲಿ ಮಧುನಃ ಮಧು ಅಂದ್ರೆ ಹನಿ ಪ್ರಕೃತಿ ನೇಚರ್ ಪರಿಚಯ ಕವಿ ರಜ್ಜು ದೈರ್ಘ್ಯಂ ದೈರ್ಘ್ಯಂ ಅಂದ್ರೆ ಲೆಂತ್ ದೈರ್ಘ್ಯಂ ರಜ್ಜೋಃ ದೈರ್ಘ್ಯಂ ಭವಾನ್ ಜಾನಾತು ನೋ ದ ಲೆಂತ್ ಆಫ್ ದಿ ರೋಪ್ ರೂಢೇಃ ಉಲ್ಲಂಘನಂ ಖೇದಾಯ ಭವೇತ್ अत्र किमर्थं चतुर्थी विभक्तिः अस्ति कोऽपि उत्तरं वदतु नो नो उल्लङ्घनं महोदय अस्य वाक्यस्य पुनः अर्थं वदतु रूढिः रूढिः means that which is established which is in use भावसूचकः महोदय if you breach ekanimisam if you breach what is in practice then it will cause sadness anta radhika bagini
ಭಾವಸೂಚಕದ ಕಾರಣ ಖೇದಾಯ ಬಂತಂದ ಮಹೋದಯ. ಅರ್ಥ ಆಗಿಲ್ಲ, ಇನ್ನೊಂದ್ಸಲಿ ಹೇಳಿ. ಭಾವಸೂಚಕ ಪದ ಆದ ಕಾರಣ ಖೇದಾಯ ಚತುರ್ಥಿ ವಿಭಕ್ತಿಗಂತ. ಚತುರ್ಥಿ ವಿಭಕ್ತಿಯಲ್ಲಿ ಭಾವಸೂಚಕ ಪದ ಡಿಸ್ಕಸ್ ಮಾಡಿದ್ವಾ? ಅಲ್ಲ ತೃತೀಯ ವಿಭಕ್ತಿ. ಹಾ, ಚತುರ್ಥಿಯಲ್ಲಿ ದಾನಕ್ರಿಯಾ ಇದೆಲ್ಲ ನೋಡಿದ್ವಿ. ಇಲ್ಲೇ ಉತ್ತರ ಇದೆ. ದ ಆನ್ಸರ್ ಇಸ್ ದೇರ್ ಇನ್ ದಿಸ್ ಚತುರ್ಥಿ. ಆನ್ಸರ್ ಏನು ಅಂತ ಹೇಳಿ. ಕಲ್ಪತೆ ಅನ್ನೋ ಅರ್ಥದಲ್ಲಿ ಹಾ, ಭವೇತ್ ಕಿಂ ಭಗಿನಿ? ಭವೇತ್ ಪರಿವರ್ತನಂ ಇತಿ. ಕಲ್ಪತೆಗೆ ಆದ ಕಾರಣ. Kalpate. In the meaning of kalpate, this sentence has bhavet. So it results in anta arthadalli. Rudehe ullanghanam khedaya bhavet. It results in sadness. Iti artha. Good. जन्तुः नाशः करणीयः अभिरुचिः अवगमनम् आवश्यकम्. एतानि सर्वाणि परिचितानि पदानि. तर्हि अत्र अन्तिमः अभ्यासः षष्ठी विभक्तेः. अत्र बहुवचनं, षष्ठी बहुवचनम् एव वक्तव्यम्. अत्र लिखामि. मेघना, अवन्ती भगिनी, राधिका, शरत् महोदय, रूपा लक्ष्मी, तदनन्तरं सत्यप्रेमा भगिनी, तदनन्तरं प्रतिभा भगिनी. उत्तराणि वदन्तु मित्राणि. नलिनी प्रतिकृतीनां वितरणं कृतवती. प्रतिकृतीनां वितरणं कृतवती. वितरणं ಅಂದ್ರೆ ಡಿಸ್ಟ್ರಿಬ್ಯೂಷನ್. ಪ್ರತಿಕೃತಿ ಅಂದ್ರೆ ಕಾಪಿ, ಜೆರಾಕ್ಸ್ ಕಾಪಿ. ಪ್ರತಿಕೃತಿ is basically replication. Pratikriti is the best word to say duplicate copy. So distributed the duplicate copies. Next. Avanti Bhagini. नास्ति. राधिका भगिनी तृतीयं वाक्यं. तृतीयं वाक्यं. नदीनाम् उपरि शुष्ककाष्ठानि सन्ति. नदीनाम् उपरि शुष्ककाष्ठानि सन्ति. ड्रै वुड. नदी नाम रूफ. राधिका भगिनी. कोलाहलः श्रूयते. कस्य गृहे बान्धवाः आगताः? सत्यप्रेमा भगिन्याः गृहे. अस्तु. आश्रमे फलाण्डूनाम् उपयोगः निषिद्धः अस्ति. अर्थ ಆಗ್ಲಿಲ್ಲ ಮೇಡಮ್. फलाण्डुः नाम ಆನಿಯನ್. शरत् महोदयः. पलाण्डु ಈರುಳ್ಳಿ. ಈರುಳ್ಳಿ. अग्रिमं वाक्यं चतुर्थं. पशूनां रक्षणम् अस्माकं कर्तव्यम् अस्ति. उत्तमं. रूपालक्ष्मी भगिनी. मातॄणां मेलनं मंगलूरुनगरे प्रचलत्. प्रचलत् वा? प्राचलत्. लङ् लकारः. लङ् लकारः. सत्यप्रेमा भगिनी. ಚೇರಲ್ಲೇ ಇದೆ. प्रतिभा भगिनी. यत्र नाम लिखितम्. शिशूनां वचनेभ्यः मातरः सन्तुष्टाः जाताः. उत्तमम्. अत्र का विभक्तिः?
तृतीया विभक्तिः वचनेभ्यः इति तृतीया विभक्तिः वा? पंचमी वक्तुं पञ्चमी विभक्तिः। किमर्थं पञ्चमी विभक्तिः? कारणं। वेरी गुड। शिशूनां मुग्धवचनेभ्यः। मुग्धवचनानि ಅಂದ್ರೆ ಇನ್ನೋಸೆಂಟ್ ವರ್ಡ್ಸ್, ಇನ್ನೋಸೆಂಟ್ ಮಾತುಗಳು. ಮಾತರಃ ಸಂತುಷ್ಟಾಃ ಜಾತಾಃ. ಈ ಮೂರು ಪದಗಳದ್ದು ವಿಭಕ್ತಿ ಏನು, ವಚನ ಏನು? ಮಾತರಃ ಸಂತುಷ್ಟಾಃ ಜಾತಾಃ. ಮಾತರಃ ಬಹುವಚನ ಮಹೋದಯ. ಸಂತುಷ್ಟಾಃ ಬಹುವಚನ. ಜಾತಾಃ ಬಹುವಚನ. ಮೂರು ಪದದ್ದು ವಿಭಕ್ತಿ ಏನು? ಪ್ರಥಮ ವಿಭಕ್ತಿ. ಪ್ರಥಮ ವಿಭಕ್ತಿ. ಪ್ರಥಮ ವಿಭಕ್ತಿ ಬಹುವಚನಂ. स्त्रीलिङ्गम् स्त्रीलिङ्गं प्रथमा विभक्तिः बहुवचनं. त्रयाणामपि पदानां समाना विभक्तिः, समानं वचनं, समानं लिङ्गं. किमर्थं? विशेष्य विशेषण भावः. भावः। महोदय, कार्यकर्तानाम् आवश्यकता अधिका वर्तते। कार्यकर्तृ शब्दः कार्यकर्तानां न भवति. कार्य अन्ये उत्तरं मा वदन्तु. कार्यकर्तृ शब्दः कर्तृ, तर्हि बहुवचनं षष्ठी किं भवति? कार्यकर्तॄणाम्। कार्यकर्तॄणाम्. उत्तमं. कार्यकर्तॄणाम्. अन्तिमं वाक्यं मेघना. दातॄणाम् आवलिं गणेशः सज्जीकृतवान्. नाम प्रिपेर्ड इट. आवलिः नाम लिस्ट. दातॄणाम् आवलिं, लिस्ट ऑफ डोनर्स. गणेशः, अत्र गणेशः नाम भगवान् गणेशः न, somebody's name, somebody whose name is Ganesha. Excellent. So षष्ठी विभक्तिः समाप्ता. तर्हि श्वः भानुवासरे सप्तमी विभक्तिः. तदनन्तरं विभक्तिवल्लरी ग्रन्थः समाप्तः भविष्यति. उत्तमम्. अस्तु. Tomorrow. तर्हि सम्बोधनं भवन्तः स्वतः पठन्तु. सम्बोधने क्लेशः अधिकः नास्ति. So tomorrow we will complete Saptami Vibhakti and on 4th of January. 4th. Okay, we will have class on 3rd January. On 3rd January Saturday we will have class. On 4th January you will have a 50 marks test on Vibhakti Vallari. You please revise all the chapters from the beginning. Okay. Now I'll tell Mangala Shloka and then we will conclude. Om Sarve Bhavantu Sukhinah Sarve Santu Niramayah Sarve Bhadrani Pashyantu Ma Kaschit Dukkha Bhag Bhavet. Om Shanti Shanti Shanti.